பூமாதேவி அன்பர்கள் அனைவருக்கும் வணக்கம் நாளை பதினைந்தாம் தேதி உத்தராயண புண்ணிய காலம் மகர சங்கராந்தியில் சூரிய பகவானுக்குரிய ஆதித்ய ஹிருதயம் பாடி வழிபட்டால் மனச்சோர்வையும் நோய்களையும் தீர்த்து உடலுக்கும் சக்தி தரும் ராவணனுடன் போரிடும்போது ஸ்ரீராமர் ஆக்கமும் ஊக்கமும் பெறும் வகையில் அவருக்கு முனிவர் அகத்தியர் உபதேசித்த அற்புத ஸ்லோகம் இது இந்த ஸ்லோகம் சூரியனை துதிக்கும் வகையில் உள்ளது நாளை நாம் மகர சங்கராந்தி மற்றும் தமிழ் புத்தாண்டில் ஆதித்ய ஹிருதய ஸ்லோகம் கூறி சூரிய பகவானை வழிபடுவோம் ஆதித்ய ஹிருதயம் யுத்த பரிஷ்ராந்தம் समरे सिन्दयातं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थ स्थितं दैवदयैश्च समागम्य द्रष्टुमप्यागतोरणम् उपाकम्या प्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाभाहो शृणुकुह्यं सनातनं येन सर्वा समरे विजयिष्यशी आदित्यहृदयं पुण्यं चर्वशत्रुविनाशनं जयावहं जबेनित्यं। नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाचनं चिन्दाशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रक्ष्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं भोजयश्व विवस्वन्तं भुवनेश्वरं सर्वदेवात्मघोखेश तेजस्वी रक्ष्मिबावणः एष देवासुरगणान् लोकान् पातिकपस्तिभिः येक्ष ब्रह्मा च विष्णु च शिवक्स्कन्दक् प्रजापतिः महेन्द्रो दनदग्कालो यमक् सोमोहयमांपदिः पितरो वसवक्साध्या हयच्विनौ मरुतो मणुः वायोर्वह्निक्प्रजाप्राण ऋदुकर्ता प्रभाघरः आदित्यक् सविता सूर्यक् कहक् भूषाकभस्तिमान् स्वर्णशत्रु हरिदच्छ सहस्रार्चि शब्दशब्दिर्मरीषिमान् धिमिरोन्मदन शम्भुद्रष्ट मादाण्ड अंशुमान् हिरण्यगर्भक्षिशिरक्तपनो भाष्करो रमिः अग्निगर्भो अधिदे पुत्र छन्दगशिशिरनाशन व्योमनादतमो वेदि रुग्यजुषामफारगः न वृष्टिरपं मित्रो विन्द्यविधिप्लवङ्गमः आतपि मण्डली पिङ्खलक् सर्वधावणः कविर्विश्वो महादेजा रक्तक् सर्वभवोद्भवः नक्षत्रग्रहधाराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् ते नमः पूर्वाय किरये पश्चिमाय नमः ज्योतिर्गणानां पतये दिनातिपतये नमः जयाय जयपत्राय हर्यवाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उक्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रभोताय मार्दाण्डाय नमो नमः ब्रह्मेशा सूर्याय सूर्यायादित्य पार्वते सर्वभक्षाय रौद्राय वभुषे नमः तमोग्णाय हिमग्नाय चत्रुघ्नाय मितात्मने कृदग्नग्नाय देवाय ज्योतिषां पतये नमः तब्दसमीकरापाय वग्नये विश्वकर्मणे नमस्तमोऽ रुचये लोकसाक्षिणे नाथयत्येष वैभूतं तदेव सृजति प्रभुः भायत्येष दभत्येष वर्षत्येष कपस्तिभिः एष शुब्देषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं ये च बलं सैवाग्निहोत्रिणां वेदा च क्रदवैच्छैव क्रधूनां बलमेव च यानि लोकेषु सर्व रविप्रभुः येन मा बत्सु गान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतति राघवः भूजयस्वै न मे काक्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं द्वं वदिष्यसि एवमुक्त्वा तथा हस्त्यो जगाम च यदा कथम् महादीजा नष्टचोको भवत्तथा तारयामास सुप्रीदो राघव प्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिरासंशयशुकीर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य भृष्टात्मा युद्धाय समुभागम सर्वयज्ञेन महतावदेदश्च त्रुतो भव अतरविरवधन्निरीक्ष्य रामम् मुदितमनाक् परमं बृहष्यमानः निशि संक्षयं विदित्वा सुरगणमद्य वशस्त्वरेति